हिरण्यवर्णाभरणीं सुवर्णजलस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं विन्देयं कामश्वपुरुषाणहम् अश्वभूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रीं देवीमुपक्वये श्रीर्मादेवी कृष्णां नेतपसोति जातो वनस्पतिस्तोक्षोदबिल्वः तस्य फलानि तपसानन्तु मायान्तरायाशबाह्या लक्ष्मीः मावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्यो स्वान्निन्देयं पुरुषाणहम् ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् दृष्टि अदे दृष्टि परदृष्टि सर्पदृष्टि सर्वदृष्टि विषम सर्वदोषं नाशे नाशे पत् स्वाहा स्वाहा ओम ह्रीं दुर्गे भगवती मनोकर्मः जिह्वा विशासी उत्सादय उत्सादय दृष्टि अदे दृष्टि परदृष्टि सर्पदृष्टि सर्वदृष्टि विषम सर्वदोषं नाशे नाशय पत् स्वाहा स्वाहा ओम हिरण्यवर्णाभरणीं सुवर्णजलस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवकामिनीं सुवर्णजलस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहम् अश्वपूर्वामृतमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मादेवी क्षदां कांसो अस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं भस्मे स्थितां पद्मवर्णां तामिगोपक्वये श्रियं चन्द्रां प्रभासा ज्वलन्तीं श्रियं लोके देवजुष्टां धारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि चार्तो वनस्पतिस्तवृक्षोदबिल्वः तस्य फलानि तपसानन्तु मायान्तरायश्च बाह्या लक्ष्मीः उपैतमां देवसकीर्तिश्चमनिनाथः प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिमृत्युं ददाति मे श्रुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् आबोधिमसमर्थं च सर्वान् निन्दमे गृहात् गन्धध्वारान्ध्रादर्शान्त्यपुष्टां करीष्णीं ईश्वरीं सर्वभूतानां तामिगोपक्वये श्रियम् मनसक्काममागो दिम्वास सत्यमसीमहि पशूनां रूपमन्यस्व मयि श्रीशेतांशां कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि शिक्लीदवसमे गृहे यशदेवी मातरं श्रियं वासे मे कुले आत्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं पुष्टिं जातवेदो मावः आत्रां यष्करिणीं मिष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्यो स्वान्निन्देयं पुरुषाणहम् अस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां विकल्पक्वये श्रियम् आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तवृक्षोदबिल्वः तस्य फलानि तपसानन्तु मायान्तरायश्च बाह्या लक्ष्मीः उपैतमां देवसकीर्तिश्चमनिनाथः प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिमृत्युं ददाति मे श्रुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् आबोधिमसमर्थं च सर्वान् निन्दमे गृहात् गन्धध्वारादुरादर्शान्त्यपुष्टां करीष्णीं ईश्वरीं सर्वभूतानां तामिगोपक्वये श्रियं मनसक्काममागो दिम्वास सत्यमसीमहि पशूनां रूपमन्यस्व मयि श्रीशेतांशः कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि शिक्लीदवसमे गृहे यशदेवी मातरं श्रियं वासे मे कुले आत्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः आत्रां यष्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्यो स्वान्निन्देयं पुरुषाणहम् ओम ओम ह्रीं त्रिपुरसुन्दर्यै नमः ओम ह्रीं हृदयदेव्यै नमः ओम ह्रीं शिरोदेव्यै नमः ओम ह्रीं शिखादेव्यै नमः ओम ह्रीं कवचदेव्यै नमः ओम ह्रीं नेत्रदेव्यै नमः ओम ह्रीं वस्त्रदेव्यै नमः ओम